हरि हरि ओम नमो भगवते वासुदेवाय अथ द्वादशोध्याय श्रीमद्भागवत महापुराण को संपूर्ण विषय वस्तु को सार संक्षेप सुत उवाच नमो धर्माय महते नमः कृष्णाय वेदसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्षे सनातनान् एतद्वः कथितं विप्रा विष्णुश्चरितमद्भुतं भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितम् अत संकीर्तितः साक्षात् सर्वपापहरो हरिः नारायणो ऋषिकेशो भगवान् सत्त्वं पतिः अत्र ब्रह्मपरं गुह्यं जगतः प्रवापेयं ज्ञानं च तद्व्याख्यानं प्रोक्तं विज्ञानसंयुतं भक्तियोगः समाख्यातो वैराग्यं च तदाश्रयं परि परीक्षितमुपाख्यानं नारदाख्यानमेव च प्रायोपवेशो राजस्य विप्रशापात् परीक्षितः शुकस्य ब्रह्मसभस्य संवादस्य परीक्षितः योगधारणयोत्क्रान्तिः संवादो नारदादयः अवतारानुवृत्तं च सर्गः प्राधान्यको गतः विद्रोद्धवसंवादः क्षेत्रिमैत्रेयोस्ततः पुराणसंहिता प्रश्नो महापुरुषसंस्थितिः ततः प्राकृतिकः सर्गः सर्ववैकृतिकाशये ततो ब्रह्माण्डसम्भूतिर्वैराजः पुरुषो यतः कालस्य स्थूलसूक्ष्मस्य गतिः पद्मसमुद्भवः भुव उद्धरणेयं बोधेर हिरण्याक्षबोधो यथा उदतीर्गवात्सर्वो रुद्रसर्गस्तथैव च अर्धनारीनरस्याथ यतः स्वयंभुवो मनोः सतरूपा च या स्त्रीणा माद्या प्रकृतिरुत्तमा सन्तानधर्मपत्नीनां कर्दमस्य प्रजापतेः अवतारो भगवतः कपिलस्य महात्मनः देवभूत्यास्य संवादः कपिलेन च भीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चात् पृथुः प्राचीनबर्हिषः नारदस्य संवाद ततः प्रयव्रतं द्विजः नावेस्ततोऽनुचरित वृषभस्य भरतस्य च दीपवर्षसमुद्राणां दीर्घदीपवर्णनं ज्योतिषप्रस्य संस्थानं पातालनरकस्थितिः दक्षिणं पतेतोभ्यस्तकृणां च सन्ततिः यतो देवासुरनराष्ट्रियन्नरसयादयः त्वाष्टस्य जन्मनिधनं पुत्रयोश्चेन्दितेर्भियः वैद्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावताराश्च विष्णुर्हयशिरादयः कौरुन्धानन्तरं माच्यं वामनं च जगत्पतेः क्षीरोदमथनं तर्व दमृताथे दिवौकसां देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्मतद्वंशः सुदीर्णस्य महात्मनः इलोपाख्यानमत्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं ससादाद्यामृगादयः सौकन्यं चातु सर्यातेः ककुत्थस्य च धीमतः खड्वाङ्गस्य च मान्धातुः सौवरे सगरस्य च रामस्य कुशलेन्द्रस्य चरितं किलिशापहं निवेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भारवेन्द्रस्य निक्षत्रकरणं भुवः ऐलस्य सोमवंशस्य ययातिर्नवंशस्य च दौष्यन्तिर्भरतस्यापि सन्तनोस्तत्सुतस्य च ययातिर्यशपुत्रस्य यदुर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णार्थो जगदीश्वरः वसुदेवगृहे जन्म ततो विदिष्ट गोकुले तस्य कर्माणि पाराणि कीर्तितान्यसुरदिशः पूतनाशुकयः पानं सकतो चापनं शिशोः तृणावर्तस्य निष्पेष तथैव भगवत्सयः धेनुकस्य सह भ्रातुः प्रलम्बस्य च संशयः गोपानां च परित्राणं दावाग्नेः परिसर्पतः दमनं काव्यस्याहेर् महाहेर्नन्दमोक्षणं ब्रह्मचर्या तु कन्यानां यत्र तुष्टोचितो दतैः प्रसादेभ्यो विक्राणां च अनुपापनं गोवर्धनोद्धारणं च शक्रस्य शिरभे रथे यज्ञाभिषेकं कृष्णस्य रात्रिषु शङ्खचूडस्य दुर्बुद्धिर्वधोरिष्ठस्य केशिनः अकुरागमनं पश्चात् प्रस्थानं रामकृष्णयोः प्रयस्त्रीणां विलापश्च मथुरालोकनं ततः करमुष्टिकचाङ्गुरे कंसादीनां च यो वयः मृतस्यानयनं शृणुः पुनः चान्दीपनिर्गुरोः मथुरायां निवसता यच्चक्रस्य यत्प्रियं कृतमुद्धवरामाभ्यां युतेन हरिणा द्विजः जरासन्धसमानीत सैन्यस्य बलः कातनं यवनेन्द्रस्य कुशस्थल्यान्निवेशनम् आदानं पारिजातस्य सुधर्मायाः सुरालयात् रुक्मिण्या हरणं युधे प्रमुख्य द्विशतो हरे हरस्य द्विमणं युधे बाणस्य भुजकृन्तनौ भुजकृन्तनौ प्राग्ज्योतिषपतिं हत्वा कन्यानां हरणं च यद् चैद्यपौण्डकशाल्वानां दन्तभक्तस्य दुर्मतेः संवरो द्विविधः पीठो मुरः पञ्चजनादयः माहात्म्यं च बधस्तेषां वाराणस्याश्च दाहनं भारावतरणं भूमेर् निमित्तीकृत पाण्डवान् विवृषापापदेशेन संहारः स्वकुलस्य च उद्वसत संवादो वासुदेवस्य चार्भुतः यत्रात्मविद्याखिला प्रोक्ता धर्मविनिर्णयः ततो मम मत्परित्याग आ
आत्मयोगानुभावतः युगलक्षणवृत्तिश्च कलवनिर्णयमुपप्लवः चतुर्विधस्य प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षेर् विषुरातस्य धीमतः शाखा प्रणयन मृषेर्मार्कण्डेयस्य च सत्कथा महापुरुषविन्यासः सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठा यत्पृष्टोऽहमिहास्मि वः लीलावतारकर्माणि कीर्तितानि ह सर्वशः पतितः स्खलितस्तातः छित्त्वा वा विवशो ब्रुवन् हरये नम इत्युच्चैर्मुच्यते सर्वपातकात् पतितः स्खलितस्तातः छित्त्वा वा विवशो ब्रुवन् हरये नम इत्युच्चैर्मुच्यते सर्वपातकात् सङ्कीर्तिमानो भगवान् नन्दः सुतानुभावो व्यसनं हि पुंसान् प्रविश्य चित्तं विदुनोत्यशेषं यथा तमोर्को भ्रमिवाति वातः विषागिरस्ता ह्यसति रसर्कथा न कथ्यते यद्भगवान् अधोक्षयः तदेव सत्यं तदुभैव मङ्गलं तदेव पुण्यं भवतद् भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव सस्वन् मनसो महोत्सवं तदेव स्वकारणं शोषणं नृणां यदुत्तमश्लोक यशो नु गीयते न तद्वचश्चित्रप न तद्वचश्चित्रपदं हरिर्यशो जगत्पवित्रं प्रगृणीतकरिचित् तद्ध्वांसतीर्थं तद्ध्वांसतीर्थं न तु हंससेवितं यत्राश्रुतस्तत्र हि साधवो मदा सवाग्विसर्गो जनता घसं प्लवो यस्मिन् प्रति श्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यच्छ्रुवन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्येच्छुतभागवर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न हर्पितं कर्म यदप्यनुतं यशस्रियामेव परिश्रमः परो वर्णाश्रमाचार तपः श्रुतादिषु अविस्मृतिः श्रीधरपादपद्मयोर्गुणानुवादश्रवणादिभिर्हरेः अविस्मृतिः कृष्णपदारविन्दयोः क्षिणोत्यभद्राणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं यूयं द्विजाग्र्य यूयं द्विजाग्र्य यूयं द्विजाग्र्य बत भूरिभागा यच्छ स्वदात्मन्यखिलात्मभूतं नारायणं देवमदेव मीश मदस्रवा वा भजता विवेश अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षिभक्त्रात् प्रायोपवेशे निपतेः परीक्षितः सदशिष्यणां महतां च शृणुताम् एतद्वा कथितं विप्राय कथनीयोरु कर्मणा महात्म्यं वास्तेवस्य सर्वाशुभविनाशनं य एवं सावे नित्यं यामक्षणमनन्यधिः श्रद्धावान् यो न शृणुयात् पुनात्यात्मानमेव सः द्वादश्यामेकादश्यां वा शृणन्नायुष्यवान् भवेत् शृणन्नायुष्यवान् भवेत् पठत्यनश्नन् प्रतस्ततुः ततो भवत्यपातकी पुष्करे मथुरायां च द्वारवत्यां यतात्मवान् उपोष्य समितामेतां पठित्वा मुचिते भयात् देवता मुनयः सिद्धाः पितरो मनवो निर्वाह यच्छन्ति कामान् गृणतः शृणन्तो यशकीर्तनात् ऋचो यजं शिशामानि द्विजोधित्यानुबिन्दते मधुकुल्याघृतकुल्या पयःकुल्याश्च तत्फलं पुराणसमिता मेधा मधित्य प्रयतो द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं प्रयत विप्रोधित्याप्नुयात् प्रज्ञां राजन्यो दधिमेखलां वैश्यो निधिपतित्वं च शूद्रः शुद्धेत पातकात् करिमदसंहतिकालनोऽखिलेशो हरिरिति हरिरितरत्र न गीयते ह्यमेषम् इह तु पुनर्भगवान् शेषमूर्तिः परिपठितोऽनुपदं कथा प्रसङ्गैः तमहमजमनन्तमात्मतत्त्वं जगदुदयस्थितिसंयमात्मशक्तिं द्विपतिभिरजसक्र शङ्करादेर्दुरवसितस्तवमच्युतं नतोऽस्मि उपचितनवशक्तिभिः स्वात्मन् निपरचितस्थिरजङ्गमालयाय भगवत उपलब्धिमात्रधाम्ने सुरविसभाय नमः सनातनाय स्वसुखनिवृत्तचेतास्तद्विदस्तान्यभावो व्यजितरुचिरलीलाकृष्टसारस्तदीयं व्यतनुत कृपया यस्तत्त्वदीपं पुराणं तमखिल ब्रजनागणं व्यासशूनुं नतोऽस्मि तमखिल ब्रजनागणं व्यासशूनुं नतोऽस्मि इति श्रीमदात्मापाणिपादं सन्तां दशकन्दे दश द्वादशस्कन्दार्थ निरूपणं नाम द्वादशोऽध्यायः श्रीहरये नमः श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे पिबस्वामित देव गोविंद दामोदर माधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रतांग पाणि गोविंद दामोदर माधव